నారాయణీయం దశకం 75 ప్రాతः సంత్రస్తభోజా क्षितिपतिवचसा प्रस्तुते मल्लतूर्ये सङ्गे राज्ञां च मञ्चा नभियुषि गते नन्दगोपेऽपि हर्म्यं कंसे सौधाधिरूढे त्वमपि सह बलः सानुगच्छारुवेषो रङ्गद्वारं गतो भूः कुपितकुवलया पीडनागावलीडम् पापिष्टापेहि मार्गा द्रुतमिति वचसा निष्ठुरक्रुद्धबुद्धेः अम्बष्टस्य प्रणोदा दधिकजवजुषा हस्तिना गृह्यमाणः केळीमुक्तोत गोपीकुचकलसचिरस्वर्धिनं कुम्भमस्य व्याहत्यालीयतास्त्वं चरणभुवि पुनर्निर्गतो वल्गुहासी हस्तप्राप्योऽप्यगम्यो झटिति मुनिजनस्येव धावन् गजेन्द्रं क्रीडन्नापत्य भूमौ पुनरभिपततस्तस्य दन्तं सजीवम् मूलादुन्मूल्य तन्मूलगा महितमहामौक्तिकान्यात्ममित्रे प्रादास्त्वं हारमेभिर्ललितविरचितिं राधिकायै दिशेति गृह्णानं दन्तमंसे युतमथ हलिनारङ्गमङ्गा विसन्तम् त्वां मङ्गल्याङ्गभङ्गीरभसहृतमनोलोचना वीक्ष्य लोकाः हंहोदन्योऽनुनन्दो नहि पशुपालाङ्गनानो यशोदा नो नोदन्ये क्षणा नो नोदन्ये क्षणाः स्म श्रीजगति वयमेवेति सर्वे सशंसुः पूर्णं ब्रह्मैव साक्षान् निरवधि परमानन्दसान्द्रप्रकाशं गोपेषु त्वं व्यलासिर्न खलु बहुजनैस्तावदा वेदितो भूः दृष्ट्वा त्वां तदेदं प्रथममुपगते पुण्यकाले जनोगाः पूर्णानन्दा विपापा सरसमभिजगत्स्वत्कुकृतानि स्मृतानि चाणूरो मल्लवीरस्तदनु सृपगिरा मुष्टिको मुष्टिशाली त्वां रामं चाभिपेदे घटघटितिग्मिथो मुष्टिपातातिरूक्षम् उत्पातापातनाकर्षण विविधरणान्या सतां तत्र चित्रं मृत्यो प्रागेव मल्लप्रभुरगमदयं पूरिसो बन्धमोक्षान् हादिकष्टं कुमारौ सुललितवपुषौ मल्लवीरौ कठोरौ न द्रक्ष्यामो व्रजामस्तर्वितमिति जने भाषमाणे तदानीं चाणूरं तं करोद्ब्राह्मण विगणदसुं पोथयामासितोर्व्यां पिष्टो भून्मुष्टिकोऽपि द्रुतमथ हलिना शिष्टैर्दधावे कंसः संवार्य तूर्यं खलमतिरविधन् कार्यमार्यान् पितृंस्तान् अहं तुं व्याप्तमूर्तेस्तव च समशिष्टदूरमुत्सारणाय हृष्टो दुष्टोक्तिभिस्त्वं गरुड इव गिरिं मञ्चन्नुदञ्चत् खड्गव्या वल्गदुःसङ्ग्रहिमपि च हठात् प्राग्रहीरौग्रसेनिं सद्यो निष्पष्टसन्धिं भुवि नरपतिमापात्य तस्योपरिष्टात् त्वय्यापात्ये तदैव त्वदुपरि पतिता नाकिनां पुष्पवृष्टिः किं ब्रूमस्तदानीं सततमपि भिया त्वद्गतात्मा सवेजे सायुज्यं त्वद्दोत्था परमपरमियं वासनाकालनेमेः तद्भ्रातॄनष्टपिष्ट्वा द्रुतमथ पितरौ सन्नमन्नुग्रसेनं कृत्वा राजानमुच्चैर्यदुकुलमखिलं मोदयन् कामदानैः भक्तानामुत्तमं चोद्धवममरगुरोराप्तनीतिं सखायं
लब्ध्वा तुष्टो नगर्यां पवनपुरपतेर्वृन्दि मे सर्वरोगान् नारायण अखिल गुरो भगवन्नमस्ते सर्वं श्रीकृष्णार्पणमस्तु।